विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महाबुद्धिर्महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भवित्मात्मा भूतान्तःकरणः शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तप्रकाशकः वाक्प्राणपरं प्राणः प्रीतात्मा प्रियतः प्रियः नयः सहस्रपात्साधुर्दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा प्रचेता वायुवाहनः समाहितमतिर्धाता विधाता कृतमङ्गलः कपर्दी कल्पकृदुदः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनङ्वरः अविचिन्तं व्यभूश्रेष्ठो महायोगी महेश्वरः कान्तः कमादिरादित्यो नियतात्मा निराकुलः कामः करुणिकः कर्ता कमलाकरबोधनः सप्तसप्तिर्चिन्त्यात्मा महाकारुणिकोद्यमः सञ्जीवनो जीवनाथो जगज्जीवो जगत्पतिः अजयो विश्वनीलयः संविभागो वृषध्वजः वृषकपिः कल्पकर्ता कल्पान्तःकरणो रविः एकचक्ररथो मौनी सुरथो रथिनङ्वरः अक्रोधनो रश्मिमाली तेजोरशिर्विभावसुः दिव्यकृत्तीनकृद्देवो देवदेवो दिवस्पतिः धीरनाथो हविहोर्ता दिव्यबाहु दिवाकरः यज्ञो यज्ञपतिः पुषा स्वर्णरेतः परावरः परापरज्ञ सकरुणीर्अंशुमाली मनोहरः प्राज्ञः प्रजापतिः सूर्य सविता विष्णुरंशुमान् सदा गतिर्गन्धबाहु विहितो विधिराशुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विहगोवरः हर्यश्वो हरिताश्चश्च हरिदर्शो जगत्प्रियः चम्बकः सर्वतोमानो भवितात्मा विषग्वरः आलोककृल्लुकनाथो लोकलोकनमस्कृतः कालकल्पान्तको वह्निस्तपनः सम्प्रतापनः विरोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विधिधाम्बरभूषणः खगः प्रतर्दनो धान्यो हयगो वाग्विशारदः श्रीमाक्षशिशिरो वाङ्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो पशुप्रदः कामचारो महामायो महेशो विदिताशयः तीर्थक्रियावान् सुनयो विभवो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्य कुण्डली कवचीरति हिरण्यरेतसप्तश्च प्रयतात्मा प्ररङ्तपः बुद्धिमान् अमरा श्रेष्ठो रुचिष्णो पातशासनः समुद्रो धनदो धाता मान्धाता कश्मलापः तमग्नो भान्तः वह्निर्भूतान्तःकरणो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमातवरं नित्यादितो नित्यरथः सुरेशः सुरपूजितः अजितो विजयो जेता जन्मस्थावरदात्मकः जीवानन्दो नित्यकामी विजेता विजयप्रदः पर्यनोऽग्निस्थितिस्तेया
शाविरो नूर्निरञ्जनः प्रद्योतनो रथारूढ सर्वलोकप्रकाशकः ध्रुवो मेधि महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुतङ्पतिः मरुद्वन्द्वः स्पष्टा भागो भागोर्यमापतिः वरुणांशो जगन्नाथः कृतः सुलोचनः विवस्वान् हनुमस्कर्य कारणं तेजसंनिधिः असङ्गवामि दिग्मांशूर्धर्मदीप्तदीदितिः सहस्रधितिदिग्भग्नः सहस्रंशो दिवाकरः गभस्तिमान् विदितिमान् षड्विमान् अतुलद्युतिः भास्करः सुरकार्याज्ञ सर्वज्ञस्तिक्नदीदितिः सुरज्येष्ठः सुरपतिर्बहू योगवचस्तगुंपतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्ति बृहस्पतिः अहिमानुजितो धीमान् अम्युक्तो कीर्तिवर्धनः महावैद्यगणपति गणेशो गणनायकः तीव्रप्रतापनस्तापि तापनो विश्वतापनः कार्ताश्वरो ऋषिकेशः पद्मनन्दोऽभिनन्दितः पद्मनाभो मृताहारः स्थितिमान् केतुमन्नवः अनाद्योऽन्तोऽच्युतो विश्वो विश्वामित्रो गृणीविराट् अम्युक्तो कवची वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः दीर्घहीरेणुरसः समायुक्तः समाहितः धूम्रकेतुर्धर्मरतिः संहर्ता स्वयंमो यमः प्रणतार्तिहरो वादी सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्तः तामसः सुमनोहरः हरि हरि हर्यो वायु ऋतुः पालनदूतिः सुखसेव्यो महातेजा जगतामन्तकारणं महेन्द्रो विष्णुतो स्तोत्रं स्तुतिहेतु प्रभाकरः सहस्रकल आयुष्मान् आरोषः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणः कल्पिनाम्बरः आरोग्यकर्मणं सिद्धि वृद्धिर्सिद्धिविरस्पतिः हिरण्यरेत आरोग्यं विद्वान् बन्धुर्भूतो महान् प्राणवान् धृतिमान् धर्मो धर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुनिवारणः प्रांशुर्विद्योतनो द्योतोः सहस्रकिरणः कृतिः केयूर्भूषणोद्भाषी भाषितो भाषणो नलः षडण्यतिहरो होता अद्युतः खगसत्तमः सर्वदूतो महाद्योतो सर्वदूतीकरो मलः कल्याणकल्याणाकरः कल्पः कल्पकरः कविः कल्याणकृतः कल्पवपु सर्वकल्याणभाजनः शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मसूनय सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चशामीशस्त्रैलोक्येषु वशानुगः तेजस्वी सुषयंवर्णी वर्णाध्यक्षो बलप्रियः यशस्वी वेदनिलयस् तेजस्वी प्रकृतिस्थितः प्रकाशकः शीघ्रगतिराशुकः श्रुतिमान् खगः गोपतीर्घः देवेशो भौमानेकः प्रभञ्जनः जनिता प्रजगण्डीवो दीपः सर्वप्रकाशकः
विशिष्ट विशिष्टात्मा विधेयो ज्ञानशोभानः महाश्वेता प्रियो ज्ञायः सामगो मोददायकः सर्ववेदप्रभीतात्मा सर्ववेदोकयालयः वेदमूर्तिश्चतुर्विदो वेदवृत् वेदपारगः क्रियावान् अतिरोचिष्णुर्वर्यांश्च परप्रदः व्रतधारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारक्षरो दिव्य विद्यवान् विदिताशयः अकारभूषणो भूष्वो भूष्णुर्भवनपूजितः चक्रपाणिर्वज्रधरः सुवेशो लोकवत्सलः राज्ञपतिर्महाबहु प्रकीर्तिविकृतर्गुणः अन्धकारपः श्रेष्ठो योगवर्तो युगादिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभशोभा शुभकर्मा शुभस्पदः सत्यवान् प्रीतिमानर्चो अकारो वृद्धिदो नलः बलभृत् बलगो बन्धुर्बलवान् हरिणाङ्गरः अनङ्गो नागरानिन्द्रः पद्मयोगिर्गणेश्वरः संवत्सरः ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेश्वरः पद्मयोनिर्भवो नरसदुतिः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पितर्वासः कृष्णवासा दिग्वासातीन्द्रियहरि अतीन्द्रनेकरूपात्मा स्कन्दः परः पुरञ्जयः शक्तिमान् सुरदृग्वशान् मोक्षहेतुर्योनिजयः सर्वदर्शोदितो दर्शो दुःस्वप्नाशुभनाशनः मङ्गल्यकर्तकर्णीवेगवान् कश्मलापः स्पष्टाक्षरो महामन्त्रो निशको यजनप्रियः विश्वकर्मा महाशक्तिर्ज्योतिरीश विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूह प्रियदर्शनः अश्विनो वेदनीलयो वेदविद् विदिताशयः प्रभाकरो जितरिपुः सुजनो ऋणसारथिः कुबेरसुरथो स्कन्दो महितो विहितो गुहः ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डनः भास्करः सततानन्दो नन्दनो नन्दिवर्धनः मङ्गलोपथ्यमङ्गलवान् मङ्गलो मङ्गलापः मङ्गलचारचरितः शीर्णः सर्वव्रतो व्रतिः चतुर्मुख पद्ममाली भूतात्मा प्रणतार्थितः अकिञ्चनः सत्यसन्धो निर्गुणो गुणवान् गुणी सम्पूर्णः पुण्डरीकाक्षो विधेयो युगतत्परः सहस्रांशुश्रुतपतिः सर्वसंसुमतिः शुभा मनोमाल्यदामा घृतहारो हरिप्रियः ब्रह्मप्रचेतप्रतीर्थः प्रतीतात्मा स्थिरात्मकः शतबिन्दुः शतमघो गर्याण अनलप्रभुः धीरो महत्तरो धन्यः पुरुषो पुरुषोत्तमः विद्याधराधिराजो हि विद्यावान् भूतिदस्थितः अनिर्देश्य वपुः श्रीमान् विश्वात्मा बहुमङ्गलः सुस्थितः सुरथः स्वर्णो मोक्षधारणिकेतनः निर्दन्दो दन्दः सर्गः सर्वगसम्प्रकाशयः दयालुः शुष्मरि शान्ति हेमखेमस्थितिप्रियः भूतरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराः प्रियकृत् दाता भोक्ता भयप्रदः चतुर्वेदधरो नित्यो विनिद्रो विविधाशनः चक्र
पुष्करणीभो वसुमान् वसवप्रियः वसुमान् वासवस्वामी वसुराता वसुप्रदः बलवान् ज्ञानवांस्तत्त्वम् ओङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निधिर्नकृत् भगवान् करणवः नीलकण्ठो धनाध्यक्षश्चतुर्वेद प्रियं वदः वषट्कारो हुतं होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणो बुधः स्वन्नागक्षपनो वायु सुरसुरनमस्कृतः विग्रहो विमलो विन्दुर्विशुको विमलत्वतिः दोतिदो दोतनो विद्वान् विविद्वान् वरदो बलि धर्मयो निर्महात्महो विष्णुभ्राता सनातनः सावित्री भावितो राजा विस्मृतो विघ्नविराट् सप्तार्चि सप्ततोरग सप्तलोकनमस्कृतः सप्ननोह जगन्नाथ सुमना शुभनप्रियः सर्वात्मा सर्वकृत्सृष्टि शक्तिमान् सप्तमी प्रियः सुमेधा माधवो मेध्यो माधवी मधुसूदनः अङ्गिरा गतिकालज्ञो धूमकेतु सुकेतनः सुखी सुखप्रदः सौख्यं कामिकान्तिप्रियो मुनिः सन्तापनः सन्तपनः आतपी तपसङ्पतिः उग्रशवासहस्रोषः प्रियङ्कारो प्रियङ्करः प्रीतो विमोनरो गोदो जीवनो जगताङ्पतिः जगत्पिता प्रीतमाना सर्वस्वर्वगुहावलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयः श्रेयस्करो ज्यायानुत्तमोत्तम उत्तमः उत्तमोऽथ महामेरुर्धारणो धरणीधरः धराधरो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथपतिः परमाणो मितानलः उत्तरोऽनुत्तरोस्तापि तारापतिर्पाङ्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वर्वानुविर्हकारिष्टो विशिष्टो कृष्टकर्मकृत् व्याधिप्राणाशनः क्षेमः शूरः सर्वजिताम्बरः एकनाथो रथाधीशः शनैश्चर पितासितः वैवशत्वगुरो मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहारसञ्चारी प्रत्युत्तोदुतितो नलः सन्तानकृत्परो मन्त्रो मन्त्रमूर्तिर्महाबलः श्रेष्ठात्मा सुप्रियः शम्भोर्महातामीश्वरेश्वरः संसारगतिविच्छेता संसारार्णवतारकः सप्तजिह्वा सहस्र
इति श्री सूर्यसहस्रनामस्तोत्रम् सम्पूर्णम्।